लिपिकौतुकं द्वितीयं श्रवणानुलेखनं भाषा कन्नडा अक्षराणि ग गा गि गी गु गू गृ गृ गे गै गो गौ गं गः लिप्यन्तरे अपि दर्शितम्। अस्मिन् भागे भारतदेशस्य कस्याश्चित् देवनागरी व्यतिरिक्तायाः लिप्याः ईषत् उपस्थापनं भविष्यति। चितया लिप्या किञ्चन पदं दर्शितं भवति, तदनु अस्मिन् भागे एतस्य पदस्य अक्षराणि यथा दर्शिते पदे लिखितं तथा यत्र कुत्रापि प्रयुक्तानि भवन्ति तदा तानि अक्षराणि चितायां लिप्याम् एव भवन्ति। भवद्भिः तत् स्मृत्वा साधुरूपेण पठनीयं भवेत्। अस्मिन् मासे कस्यचित् व्यञ्जनस्य गुणितरूपाणि दर्शितानि सन्ति। उदाहरणं गै धातोः रूपाणि गायति, गीयते, गास्यति, गातव्यं, गानीयं, गीतः, गीता, गीतं, गीतवान्, गीतवती, गायन्, गायन्ती, गातुं, गीत्वा। एतस्य पुनर्लेखनं भिन्नलिप्या परन्तु पदानि समानानि एव। गै धातुः गायति, गीयते, गास्यति, गातव्यं, गानीयं, गीतः, गीता, गीतं, गीतवान्, गीतवती, गायन्, गायन्ती, गातुं, गीत्वा। कथाकथनदिनोत्सवे वक्तुः विश्वासमहोदयस्य भाषणात् किञ्चित् इतः ततः स्वीकृतः भागः। अमरकोशकारः नामलिङ्गानुशासने वदति प्रबन्धकल्पना कथा इति। भरतमुनिः तु सा बह्वनृता स्तोकसत्या इति वदति। स्तोकसत्यत्वं तथैव लोकरञ्जकत्वम् एतत् कथायाः लक्षणम् इति वयं ग्रहीतुं शक्नुमः। अतः अस्माकं देशे प्रतिगृहम् अपि कथाकथनपरम्परा अस्ति एव। इतिहासत्वेन पुराणत्वेन च प्रसिद्धं ग्रन्थद्वयं वर्तते। श्रीमद् रामायणे भगवान् वाल्मीकिः तत्र तत्र कथाः कथयति। बालकाण्डे एव यदा विश्वामित्रमहर्षिः दशरथसमीपम् आगत्य ताटकासंहारार्थं स्वस्य यज्ञस्य रक्षणार्थञ्च रामलक्ष्मणौ नयति, सः अरण्यमार्गेण गमनावसरे रामलक्ष्मणौ उद्दिश्य कथाः कथयति। यदा ते गङ्गानदीं पश्यन्ति तदा विश्वामित्रमहर्षिः विस्तरेण गङ्गावतरणस्य कथां श्रावयति। ततोपि अग्रे गमनानन्तरम् अहल्यायाः कथां कथयति। अरण्यकाण्डस्य एकां लघ्वीं कथां स्मर्तुं शक्नुमः। रामः, लक्ष्मणः, सीता च अरण्यमार्गेण गच्छन्ति स्म। तस्मिन् अवसरे रामेण लक्ष्मणेन च आयुधं गृहीतम् आसीत्। सीतायाः मनसि विचारः प्रवर्तते, आयुधानां ग्रहणं भवति चेत् गच्छता कालेन मनुष्यस्य मनसि विकारः भवितुम् अर्हति। पूर्वं कदाचित् एवं प्रवृत्तं। कश्चन तापसः तपः कर्तुम् आरब्धवान् आसीत्। तस्य तपोभङ्गः करणीयः इति बुद्ध्या इन्द्रः तस्य समीपं वेषान्तरेण आगतवान्। स्वीयं खड्गं दत्त्वा प्रार्थितवान्, कृपया कञ्चित् कालम् एतं खड्गं रक्षतु इति। तापसः अङ्गीकृतवान्। इन्द्रः ततः गतवान्। तदनन्तरं खड्गस्य रक्षणं करणीयम् इति बुद्ध्या सः तापसः
यत्र यत्र गच्छति तत्र तत्र तं खड्गं नयति स्म। एवं खड्गं नयन् सः निरुद्देश्यतया एव खड्गं चालयति स्म। वृक्षाः लताः छिन्नाः, क्रमशः मृगाः अपि छिन्नाः। गच्छता कालेन तापसस्य मनसि हिंसायाम् आसक्तिः प्रवृद्धा अभवत् इति। एतां कथां श्रावयित्वा सीता रामं वदति, भवान् सर्वज्ञः, अतः केवलं स्नेहात् च बहुमानात् च स्मारये न तु शिक्षये इति उक्त्वा एव एतं विषयं स्मारयत्। तन्नाम रामायणे सीता रामम् उद्दिश्य कथां कथयति।